ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे नवविंशतितमः पाठः अर्थात् 29 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् आङ्मर्यादावचने इति सूत्रे तत्र मर्यादार्थः अपि लब्धो भवति, अभिविध्यर्थोऽपि लब्धः भवति इत्येतस्मिन् विषये चर्चा कृता। तत्र वचनग्रहणसामर्थ्यात् अभिविधेः अपि ग्रहणं भवति इति यदुक्तं, तर्हि तत्र उक्तं नाम मर्यादा इति वचनं यत्र सूत्रे पठितं वर्तते तत्र समासविधायके आङ्मर्यादाभिविध्योः इति तत्र यः अर्थः आङ्गः उक्तः, अर्थद्वयम् आङ्गः यदुक्तं तदर्थद्वये आङ् इत्येतस्य कर्मप्रवचनीयसंज्ञा भवति इति तत्र उक्तम्। तदनन्तरं तत्र अपपरि आङ् तत्र पञ्चम्यपाङ् परिभिः अप आङ् परि इति एतैः कर्मप्रवचनीयैः योगे पञ्चमी विभक्तिः भवति इति तत्र पञ्चम्यपाङ् परिभिः इति सूत्रम् अस्माभिः पठितम्। अपहरेः परिहरेः संसारः, अपहरेः संसारः परिहरेः संसारः इति उदाहरणद्वयं दृष्टं। परिरत्र वर्जने भवति इत्युक्तं। ततः लक्षणादौ तु हरिं परि इति तत्र पठितम्। आमुक्तेः संसारः इति उदाहरणं दृष्टम्। आसकलात् ब्रह्म इति आङ्गः सम्बद्धम्, आङ्गसम्बद्धम् उदाहरणद्वयं दृष्टं। ततः प्रतिः प्रतिनिधिप्रतिदानयोः इति सूत्रम् अग्रे पठितम्। एतयोः अर्थयोः प्रतिः उक्तसंज्ञः स्यात् इति सूत्रस्य अर्थः दृष्टः। ततः तत्र प्रतिनिधिप्रतिदाने च यस्मात् अत्र कर्मप्रवचनीयैः योगे पञ्चमी स्यात् इति अर्थः सूत्रस्य दृष्टः। प्रद्युम्नः कृष्णात् प्रति इति उदाहरणम् एकं, तिलेभ्यः प्रतियच्छति माषान् इति च उदाहरणान्तरं दृष्टम्। अकर्तर्ऋणे पञ्चमिति अग्रिमं सूत्रं पठितं। कर्तृवर्जं यदृणं हेतुभूतं ततः पञ्चमी स्यात् इति अर्थः सूत्रस्य दृष्टः। शताद्बद्धः इति उदाहरणं, प्रत्युदाहरणं तु शतेन बन्धितः इति दृष्टं। ततः विभाषागुणे स्त्रियाम् इति सूत्रम् अस्माभिः पठितं। गुणे हेतौ अस्त्रीलिङ्गे पञ्चमी वा स्यात् इति अर्थः तत्र दृष्टः। जाड्यात् जाड्येन वा बद्धः इति तत्र उदाहरणं दृष्टं। विकल्पेन तत्र जाड्यात् इति पञ्चमी अपि दृष्टा, जाड्येन इति तृतीया अपि दृष्टा। धनेन कुलम् इत्यत्र धनशब्दः गुणवाचकः न भवति इति कृत्वा पञ्चमी न भवति विकल्पेन। बुद्धिः इति शब्दः स्त्रीलिङ्गे भवति इति कृत्वा गुणवाचकत्वे हेतुवाचकत्वे सत्यपि हेतुवाचकत्वे च सत्यपि पञ्चमी न भवति, तृतीयैव भवति। ततः योगविभागकल्पनया केचन अगुणवाचकाः शब्दाः अपि च स्त्रीलिङ्गे अपि वर्तन्ते, तथापि तत्र पञ्चमी विभक्तिः श्रूयते। तेषामपि तत्रापि नाम तेषु प्रयोगेषु अपि पञ्चमी विभक्तिः सिद्धा स्यात्। तदर्थं योगविभागकल्पना कृता। योगविभागश्च इष्टसिद्ध्यर्थपरकः इति उक्तम्, इष्टसिद्धिपरकः इति उक्तम्। अतः धूमादग्निमान् इति नास्ति घटः अनुपलब्धेः इति च उदाहरणद्वयमपि साधितम्।
ततः पृथग्विनानाभिस्तृतीयान्यतरस्यामिति तत्र सूत्रम् अस्माभिः पठितुमारब्धं। तत्र किं किं सूत्रे अनुवर्तते इति सर्वं दृष्टं। तत्र एभिर्योगे तृतीया नाम पृथगादयः ये वर्तन्ते तैः योगे तृतीया स्यात् पञ्चमी द्वितीये च इति तत्र सूत्रार्थः दृष्टः। अन्यतरस्यां ग्रहणं समुच्चयार्थम् इति तत्र सिद्धान्तः विशेषेण पठितः। पञ्चमी द्वितीये च वर्तेते इत्युक्तम्। तत्र अष्टाध्यायीक्रमे अनुवृत्तिपरकः विचारः अत्र विशेषेण अस्माभिः क्रियमाणः वर्तते। तं विचारं पुनः संस्मृत्य अग्रे गमिष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयश्च इत्थमासन्। ननु तृतीयाभावपक्षे द्वितीयैव सन्निहितत्वात् स्यात् न तु पञ्चम्यपि। षष्ठ्यतदर्थप्रत्ययेन इत्यत्र तदनुवृत्तेरभावात् अतोऽत्र पञ्चम्याः समावेशः अनुपन्नः इत्यत आह। अन्यतरस्यां ग्रहणमिति तृतीया च एतावदैव सन्निहितद्वितीयासमुच्चयसिद्धेः अन्यतरस्यामिति गुरुयत्नकरणं व्यवहितायाः अपि पञ्चम्याः समुच्चयार्थम् औव्ययानामनेकार्थत्वादिति भावः इति। यतोहि तत्र अन्यतरस्यामिति विभक्तिप्रतिरूपम् औज्येयम् अस्ति खलु। अतः समुच्चयार्थपरकत्वं स्वीक्रियते अत्र। कथयति अग्रे ननु पञ्चम्याः षष्ठ्यतदर्थ इति इत्यत्र अननुवृत्त्या इह अनुवृत्तेरसम्भवात् कथमिह तदुपस्थितिः इत्यत आह। तद् अधुना अग्रे श्रोतव्यं वर्तते। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च नवविंशः पाठः अथवा 39 पाठः अस्माकं क्रमे सम्पन्नतां गतः अभूत्। अधुना तावत् तत्र 30 पाठः कारकप्रकरणस्यास्य अस्माकं क्रमे आरब्धो भवति। तत्र अग्रे व्याख्यामनुसरामः। उच्यते पञ्चमी द्वितीये चानुवर्तेते इति। कुतः मण्डूकप्लुत्या इति शेषः नाम षष्ठ्यतदर्थप्रत्ययेन एवं खलु इत्यत्र तु तस्य अनुवर्तनं नास्ति। तर्हि मध्ये तु तेन व्यवधानं खलु भवति। तर्हि तयोः अनुवर्तनं कुतः वा न वा इति चेत् मण्डूकप्लुत्य मण्डूकवत् कूर्दनं कृत्वा अत्र एतद्विभक्तिद्वयमपि आयाति इति भावः। एवं खलु। ततः अग्रे उच्यते पृथग्रामेण इति। पृथग् मूले उदाहरणं पृथग्रामेण रामाद् रामं वा इति रामप्रतियोगिकभेदवान् इत्यर्थः। पृथग्रामेण रामाद् रामं वा नाम तत्र 3 वाक्यानि भवन्ति इति भावः। पृथग्रामेण सीता न तिष्ठति पृथग्रामात् सीता न तिष्ठति पृथग्रामं सीता न तिष्ठति इति एवं रीत्या प्रकृते वाक्यत्रयम् अत्र अवगन्तव्यं। सम्यक् रामप्रतियोगिकभेदवान् इत्यर्थः। नाम एषः रामात् पृथक् अस्ति नाम तस्मात् भिन्नः वर्तते भेदवान् वर्तते इति भावः। सम्यक्। अग्रे एवं विना नानेति नाम विना रामेण रामाद् रामं नाना रामेण रामाद् रामं वा इति नाम एवं रीत्या अन्यानि अपि वाक्यानि अत्र सम्भवन्ति।
विभक्तिविकल्पस्तु अस्ति। अग्रे उच्यते पृथग्विनानास्त्रयोऽपि भेदार्थकाः इति केचित्। नाम भेदार्थकाः एव एते वर्तन्ते, भेदार्थप्रतिपादकाः एव एते वर्तन्ते इति केचन कथयन्ति। पृथग्विनानान्तरेणर्थे हिरुङ्नाना च वर्जने इत्यमरः। वर्जनार्थेऽपि एते भवन्ति। रामस्य वर्जने सुखं नास्ति इत्यर्थः। सुखं नास्ति इति तत्र किमपि योजयितुं शक्नुमः इति अर्थः एतेषाम् उदाहरणानां भवति। यदि काञ्चित् क्रियाम् अत्र अध्याहृत्य योजयामः तर्हि इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे। एतत् सूत्रगतोदाहरणेषु च वर्तते। समीचीनं। ततः अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं वर्तते, व्याख्याता इङ्गितं करोति। कर्णे च मूले द्रष्टव्यं। कर्णे च स्तोकाल्पकृच्छ्रकतिपया, पुनः वदामि क्षन्तव्यः, कर्णे च स्तोकाल्पकृच्छ्रकतिपयस्य सत्त्ववचनस्य इत्येवं। सम्यक्। कर्णे सप्तम्यन्तं भवति, च अव्ययं भवति, स्तोकाल्पकृच्छ्रकतिपयस्य षष्ठ्यन्तं पदं भवति, असत्त्ववचनस्य इत्यपि षष्ठ्यन्तं पदं भवति। स्तोकञ्च अल्पश्च कृच्छ्रञ्च कतिपयश्च, स्तोकाल्पकृच्छ्रकतिपयन् तस्य, स्तोकाल्पकृच्छ्रकतिपयस्य अत्र समाहारद्वन्द्वः, अतः एकवचनं। सत्त्वस्य वचनं सत्त्ववचनं, न सत्त्ववचनम् असत्त्ववचनं, तस्य असत्त्ववचनस्य। षष्ठी तत्पुरुषगर्भः न तत्पुरुषः वर्तते। एवं खलु। अग्रे कथयिष्यति, नाम अन्यतरस्याम् इत्यनुवर्तते। पञ्चमी इति च नाम पृथग्विनाना विस्तृतीयान्यतरस्याम् इत्यतः अन्यतरस्याम् इत्यपि तृतीया इत्यपि पञ्चमी च तृतीया, नाम पूर्वदेव तिस्रः विभक्तयः अत्र विधीयन्ते। कर्णे तृतीया पञ्चम्यौ स्तः। मूले सूत्रार्थः अवलोक्यते। एभ्यः अद्रव्यवचनेभ्यः कर्णे तृतीया पञ्चम्यौ स्तः। तृतीया विभक्तिः पञ्चमी विभक्तिः च भवति। द्वितीया तु न भवति, एवमेव विभक्तिद्वयमेव, तृतीया पञ्चम्यौ स्तः। व्याख्याता कथयति स्तोक अल्प कृच्छ्र कतिपय एभ्यश्चतुर्भ्यः इत्यर्थः। एवं खलु। एभ्यः चतुर्भ्यः शब्देभ्यः इति भावः। कथयति असत्त्वपदं व्याचष्टे अद्रव्येति। चादयो सत्त्वे इत्यत्रापि यद्यपि अस्माभिः पठितमेव। असत्त्वं नाम द्रव्यत्वं, द्रव्यत्वं नाम तदेव तत्र लिङ्गसङ्ख्याकारकाद्यनन्वितत्वम्, एवं खलु। अद्रव्येति मूले एभ्यः अद्रव्यवचनेभ्यः कर्णे तृतीया पञ्चम्यौ स्तः। अग्रे उक्तमेव अन्यतरस्याम् इत्यनुवर्तते पञ्चमी इति च। अस्तु। अग्रे कथयति ततश्च कर्णे पञ्चमी वा इति लभ्यते। तदभावे तु तृतीया सिद्धिः वा, तदा तृतीया पञ्चम्यौ स्तोकेन स्तोकाद् वा मुक्तः इति। कोऽर्थः? लघुना आयासेन मुक्तः इत्यर्थः। आयासो न द्रव्यमिति भावः। द्रव्येत्विति मूले, द्रव्ये तु स्तोकेन विषेण हतः। किञ्चिदेव विषेण हतः इति कथयति। द्रव्ये वृत्तौ स्तोकेन विषेण हतः इति तृतीयैव इत्यर्थः। अल्पेन अल्पाद् वा मुक्तः, कृच्छ्रेण कृच्छ्राद् वा मुक्तः, कष्टेन इत्यर्थः। नाम कृच्छ्रशब्दस्य कष्टमित्यर्थः भवति। कतिपयेन कतिपयाद् वा मुक्तः, अकृत्सेन साधनेन इत्यर्थः।
कतिपयेन नाम अकृत्स्नेन नाम असमग्रेण साधनेन इति अर्थः। नाम इति उदाहरणानाम् अर्थाः उक्ताः। मूले एकमेव उदाहरणं दत्तम्, अन्यानि उदाहरणानि अध्येतारः स्वयमेव निर्मास्यन्ति इति कृत्वा अविशेषान् नोक्तानि, व्याख्यात्रा तु सर्वाण्यपि उदाहरणान्युक्तानि इति भावः। समीचीनं भवतु। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति, दूरान्तिकमूले द्रष्टव्यं। दूरान्तिकार्थेभ्यो द्वितीयः च इत्यस्ति। दूरान्तिकार्थेभ्यः पञ्चमी अस्ति, बहुवचनं। द्वितीया प्रथमान्तं पदं च इति अव्ययपदं। दूरञ्च अन्तिकञ्च दूरान्तिके ते अर्थौ येषां ते दूरान्तिकार्थाः तेभ्यः दूरान्तिकार्थेभ्यः, एवं खलु? इत्येवं विग्रहः ज्ञेयः। इतरेतरयोगद्वन्द्वगर्भबहुव्रीः समासः दूरान्तिकार्थेभ्यः इत्यत्र। अस्तु। प्रकृते पृथग्विनानाभिस्तृतीयान्यतरस्यामित्यतः तृतीया, अपादाने पञ्चमीत्यतः पञ्चमी, दूरान्तिकार्थेभ्यः षष्ठीं न्यतरस्यामित्यतः अन्यतरस्यामिति च अनुवर्तते। सम्यक्। ततः एभ्यति मूले सूत्रार्थः अवलोकितः खलु। एभ्यः द्वितीया स्यात् चात् पञ्चमी तृतीये च। व्याख्याता कथयति दूरार्थकेभ्यः अन्तिकार्थकेभ्यश्च इत्यर्थः। चकारो व्यवहितयोः अपि पञ्चमी तृतीययोः समुच्चयार्थः इति। चकारः यः सूत्रे कृतः वर्तते, व्यवहितयोः अपि, नाम मध्ये सूत्रैः व्यवधानं कृतमस्ति चेदपि पञ्चमी तृतीययोः समुच्चयार्थः, नाम पञ्चमी तृतीया चापि अत्र भवतु तदर्थम् अत्र वर्तते इति भावः। कः चकारः पठितः वर्तते इति भावः। एवं खलु। न तु दूरान्तिकार्थैः षष्ठ्यन्यतरस्यामिति सन्निहितषष्ठ्याः अपि व्याख्यानात् इति। व्याख्यानं च लक्ष्यानुरोधेन भवति इति अपि वयं जानीमः। एवं खलु। तदाह चात् पञ्चमी तृतीये चेति, एवं खलु। मूले उक्तमेव। अस्तु। प्रातिपदिकार्थमात्रे विधिरयम् नाम प्रातिपदिकार्थमात्रे इमाः विभक्तयः विधीयन्ते। पश्यन्तु तर्हि द्वितीया पञ्चमी तृतीया अपि प्रातिपदिकार्थे भवन्ति। प्रातिपदिकार्थे प्रथमैव न, द्वितीया पञ्चमी तृतीया अपि भवति, परन्तु न सर्वेभ्यः प्रातिपदिकार्थेभ्यः। दूरार्थकेभ्यः अन्तिकार्थकेभ्यश्च, अन्तिक नाम समीप इति, अन्तिकशब्दस्य अर्थः समीप इति। तर्हि व्याख्यानादिति भावः। तथा च प्रथमापवादिति फलितम्। तर्हि प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यतः प्रथमा प्राप्ता भवति, तां प्रथमां प्रबाध्य इमाः तिस्रो विभक्तयः प्रवर्तन्ते इति भावः। दूरादावसथान्मूत्रं दूरात् आवसथान्मूत्रं दूरात् पाद अवनेजनम् इति भाष्यप्रयोगात् सप्तम्यर्थे अधिकरणेत्ययं विधिः। एवम् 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 अधिकरणार्थे अपि अयं विधिः भवति इति भावः। अस्तु। तर्हि कथम् उदाहरणं मूले? ग्रामस्य दूरं दूरादूरेण वा, अन्तिकम् अन्तिकादन्तिकेन वा। ग्रामस्य दूरं ग्रामस्य दूरात् ग्रामस्य दूरेण, ग्रामस्य अन्तिकं ग्रामस्य अन्तिकात् ग्रामस्य अन्तिकेन, एवं खलु इति कथयति। ननु दूरः पन्थाः इत्यत्र कथं न पञ्चमी इत्यताः असत्त्ववचनस्येति। मूले असत्त्ववचनस्य इत्यनुवृत्तेः नेयः दूरः पन्थाः नाम असत्त्ववाचकाः एव अपेक्षिताः एते। दूर अन्तिकादयः नान्यथा। दूरः पन्थाः इत्यत्र पन्थः इति द्रव्यं, तद्विशेषणं दूरशब्दः सत्त्ववचन इति भावः। उदाहरणे तु कस्यापि विशेषणत्वेन न प्रयुक्तः दूर अन्तिक इति शब्दः। दूर इति शब्दः, अन्तिक इति शब्दश्च, एवं खलु। एवं
यदा विशेषणत्वेन प्रयुज्यते पन्थाः दूरः तदा तु द्रव्यत्वं तस्मिन् प्रविशति। लिङ्गसङ्ख्याकारकाद्यन्वितत्वात् एवं खलु कारकादिषु अन्वितत्वात् इत्युक्तं खलु। अतः तदा चेत् प्रथमैव भवति इति भावः इति एतत् सूत्रगतः कश्चन विशेषः। कथयति च अग्रे इति पञ्चमे विभक्तिः। एषा पञ्चमी विभक्तिः अत्र सम्पन्ना। अधुना उपान्तिमा विभक्तिः पठ्यते एवं खलु। नाम षष्ठी अस्ति, ततोपि अन्तिमा सप्तमी अस्ति, एषा उपान्तिमा अस्ति। षष्ठ्यां तु तावत् सन्ति महान्तः केचन विचाराः, ते यत्नेन अस्माभिः पठनीयाः। यद्यपि सर्वत्र विचाराः सन्ति एव, परन्तु विशेषेण षष्ठ्यां तत्र सन्ति विशेषाः। अस्तु, षष्ठी विभक्तिविधायकं सूत्रमादौ पठामः, मुख्यं सूत्रम्। अन्यानि अपि सन्ति, अग्रे ज्ञास्यते तद्विषये। षष्ठी शेषे इति। षष्ठी प्रथमान्तं भवति पदं, प्रथमाविभक्तेः एकवचनान्तं। शेषे इति सप्तम्यन्तं, सप्तम्याः एकवचनान्तं। तत्र प्रकृते विशेषेण अनुवृत्त्या किमपि न लभ्यते। व्याख्याता कथयति अथ षष्ठी विभक्तिः षष्ठी शेषे। को नाम शेषः कथयति उक्तादन्यः शेषः। यावान् विषयः एतावता उक्ताः, प्रथमातः आरभ्य सप्तमी यावत् सर्वम् उक्तम्। इदानीं तत्र षष्ठी वक्तव्या खलु। पश्यन्तु, द्वितीयाध्यायस्थम् इदं सूत्रं भवति। तत्र चतुर्थे पादे 50तमं सूत्रं भवति एवं खलु। तृतीयपादे सप्तमी अपि इतः पूर्वम् उक्ता वर्तते। 36तमं सूत्रं तत्रैव सूत्रे सप्तम्यधिकरणे च इत्यस्ति। ततः पश्चादिदं वर्तते वा न वा? अतः एतावता सर्वापि विभक्तिः उक्ता वर्तते अत्र विभक्तिप्रकरणे। प्रथमातः षष्ठीं यावत्, क्षन्तव्यः, प्रथमातः सप्तमीं यावत् षष्ठीं वर्जयित्वा। अतः पुनश्च कस्मिन् कस्मिन् का विभक्तिः भवति इति उक्तम् अस्ति। इदानीं तत्र प्रातिपदिकार्थादिषु प्रथमा भवति, द्वितीया तत्र कर्मणि भवति, तृतीया करणे भवति, सम्प्रदाने चतुर्थी, अपादाने पञ्चमी, अधिकरणे सप्तमी। अवशिष्टः यः सः शेषः, कः सः सम्बन्धः अवशिष्टः, तद्विषये चर्चा करिष्यते एवं खलु। कथयति अथ नैव व्याख्याता कथयति उक्तादन्यः शेषः गणयति किं कर्मणि द्वितीया इत्यादि सूत्रेषु द्वितीयादिविधिषु हि कर्मकर्तृकरणसम्प्रदानापादानाधिकरणकारकाण्यनुक्रान्तानि एवं खलु। नाम तानि पठितानि। प्रथमाविधौ प्रातिपदिकार्थोऽनुक्रान्तः, अनुक्रान्तः नाम गतः, पठितः, ततः अग्रे वयम् आगतः। एतेभ्यः अन्यः स्वस्वामिभावात् सम्बन्धः शेषपदार्थः इत्यर्थः एवं खलु। शेषत्वेन स्वस्वामिभावात् सम्बन्धः अत्र गृह्यते इति भावः एवं खलु। तत्र मूले सूत्रार्थः द्रष्टव्यः। पश्यन्तु, कारकप्रातिपदिकार्थव्यतिरिक्तः स्वस्वामिभावात् सम्बन्धः शेषः तत्र षष्ठी स्यात् इति। आदिशब्देन तत्र अन्येपि सम्बन्धः, यथा अवयवावयविभावसम्बन्धः, जन्यजनकभावसम्बन्धः, प्रकृतिविकृतिभावसम्बन्धश्च एवं खलु।
स्वस्वामिभावासम्बन्धस्य उदाहरणं राज्ञः पुरुषः इति खलु वदामः। एवम् अवयवाविर्भावसम्बन्धो भवति शरीरस्य अङ्गं वृक्षस्य शाखा इति वा। जन्यजनकभावसम्बन्धः रामस्य पुत्रः दशरथस्य पुत्रः। प्रकृतिविकृतिभावसम्बन्धः सुवर्णस्य आभरणम् इति तत्र उदाह्रियते। सम्यक् अस्तु। तर्हि तदेव स्वस्वामिभावासम्बन्धः एषः वर्तते यः कारकप्रातिपदिकार्थव्यतिरिक्तः वर्तते। इतः पूर्वं कारकाणि अपि पठितानि, प्रातिपदिकार्थोऽपि पठितः। तर्हि अवशिष्टः कः विषयः इत्येतत् सम्बन्धः अवशिष्टः। सः कीदृशः? स्वस्वामिभावादिसम्बन्धः। अस्तु, अग्रे व्याख्याता किं कथयति तत् पश्यामः। किमुक्तवान्? एतेभ्यः अन्यः स्वस्वामिभावादिसम्बन्धः शेषपदार्थ इत्यर्थः। तत्र असति बाधके सम्बन्धः विशेषरूपेण सामान्यरूपेण च भासते। असति बाधेन बाधकस्य अभावे सति सम्बन्धः यः वर्तते सः विशेषरूपेण सामान्यरूपेण च भासते। न हि निर्विशेषं सामान्यम् इति न्यायात्। उद्ग्रन्थस्थाः केचन विषयाः उच्यमानाः सन्ति, पठामः, यथामति अवगन्तुं च यत्नं कुर्मः। कथयति सति तु बाधके मातुः स्मरति इत्यादौ सम्बन्धत्वेन एव भानम्। कर्मत्वादिविशेषरूपेणापि भाने द्वितीयादिप्रसङ्गात् इति स्थितिः। मातुः स्मरति मातरं स्मरति इति उभयथा भवति। यदि बाधकं किमपि न भवति तर्हि बाधकं यदि भवति, बाधकं भवति यदि तर्हि अपि सति बाधके तु इत्युक्तं खलु। कथं राज्ञः पुरुषः इत्यत्र स्वस्वामिभावरूपविशेषात्मना सम्बन्धत्वरूपसामान्यात्मना च सम्बन्धः षष्ट्यर्थः। सम्बन्धः एव षष्ठ्यः अर्थः वर्तते। यतोहि राज्ञः पुरुषेण पुरुषस्य राज्ञा कश्चन सम्बन्धो वर्तते, अतः षष्ठी भवति। राज्ञः पुरुषः इत्यपि वक्तुं शक्नुमः, पुरुषस्य राजा इत्यपि वक्तुं शक्नुमः। यथा दशरथस्य पुत्रः इत्यपि वक्तुं शक्नुमः, पुत्रस्य दशरथः इत्यपि वक्तुं शक्नुमः। विवक्षाधीनं सम्बन्धः कमादाय वक्तव्यः वर्तते, तत्र षष्ठी विभक्तिः भवति इति भावः। आश्रयत्वादि तु संसर्गमर्यादया भासते। नाम कः कस्य आश्रयः, तत्तु संसर्गमर्यादा नाम अन्वयमर्यादया भासते। राज्ञः राजा पुरुषाश्रयत्वं भजते वा पुरुषः राजाश्रयत्वं भजते वा इति सन्दर्भानुसारं तत्र अन्वयः क्रियते। कथयति तत्र पुरुषो मुख्यं विशेष्यं सम्बन्धस्त्वादः आधेयतया पुरुषविशेषणम्। राजा तु आश्रयतया सम्बन्धविशेषणं, राजा आश्रयभूतः भवति। सम्बन्धस्तु आधेयतया राजानं प्रति विशेष्यं प्रधानप्रत्ययार्थवचनम् इति वचनेन प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् इति अस्ति खलु सूत्रं। वचनेन प्रत्ययार्थस्य प्रवृत्त्यर्थं प्रति प्राधान्यावगमात् तत्सर्वम् अग्रे पठिष्यते। अस्तु, अतएव पुरुषशब्दादपि न षष्ठी। राजनिरूपितसम्बन्धाश्रयः पुरुषः इति बोधे सम्बन्धस्य प्रवृत्त्यर्थपुरुषं प्रति विशेषणत्वेन विशेष्यत्वेन च भानानुपपत्तेः। नाम पुरुषशब्दात् कुतः षष्ठी न भवति इति उच्यमानं वर्तते। यदा तु, परन्तु षष्ठी अपि भवति, परन्तु कदा कथयति यदा तु पुरुषगतस्वत्वनिरूपितस्वामित्वरूपसम्बन्धाश्रयः राजा इति बोधः, तदा तु पुरुषस्य राजा पुरुषशब्दात् षष्ठी, पुरुषस्य राजा इति पुरुषशब्दात् षष्ठी भवत्येवेत्यन्यत्र विस्तरः। नाम उद्ग्रन्थेषु एवं शेखरादिषु एवं विस्तरेण उक्तं वर्तते भवतु इति। उद्ग्रन्थस्थः कश्चन विषयः उक्तः। इदानीं प्रकृतमनुसरामः। किं कथयति? सताङ्गतमित्यादौ कर्तृतृतीयाम् आशङ्क्याः खलु अग्रे वक्ष्यते। सताङ्गतं वस्तुतः किं वक्तव्यं? सद्भिः गतम् एवं खलु। सद्भिः गतं
येन मार्गेण अस्माभिरपि स एव मार्गः आश्रयेण इति किमपि वाक्यं सतः नाम सज्जनाः, सद्भिः नाम सज्जनैः इत्यर्थः। सदां गतम् इत्यादौ कर्तृतृतीयादिकम् आशङ्क्याः, कर्तृतृतीयादिकं नाम आदिकम् आदि इत्यनेन अन्याः विभक्तयः अन्येषु प्रयोगेषु आशङ्क्याः किं कर्मादीनामपि इति मूले अवलोक्यताम्। कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठ्येव इति। कर्मादयः वर्तन्ते खलु, तेषां यदि सम्बन्धमात्रविवक्षा क्रियते तर्हि तत्रापि षष्ठी विभक्तिः एव भवति इत्युच्यते, नान्या विभक्तिः इति कथयति। कर्मत्वकर्तृत्वादीनामपि नाम अस्य वाक्यस्य अर्थं कथयति, सिद्धान्तपरं वाक्यमिदं वर्तते। कर्मत्वकर्तृत्वादीनामपि सम्बन्धत्वसामान्यात्मना विवक्षायां षष्ठी एव नाम षष्ठीविभक्तिः एव भवति, न तु कारकविभक्तयः इत्यर्थः। कारकविभक्तयस्तु न भवन्ति इति। तथा च तस्य च वर्तमाने इति सूत्रे भाष्यं कर्मत्वादीनाम् अविवक्षाशेषः इति। सतां नाम तत्र भाष्यप्रामाण्यम् अस्ति अस्मिन् वचने। कस्मिन् वचने? कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठी एव भवति इति। सतां गतं भावेक्तः सत्सम्बन्धिगमनमित्यर्थः। सज्जनाः ये सन्ति तत् सज्जनसम्बन्धिगमनम् इति अर्थः भवति इति भावः। कर्तृत्वविवक्षायां तु सद्भिः गतमिति तृतीया भवत्येव, तदा तृतीया नाम कर्तृत्वविवक्षायां तृतीया भवत्येव, तृतीयैव च तत्र साध्वी अथवा साधुत्वं भजते। सम्बन्धमात्रविवक्षा यदि तत्र कृता अथवा सम्बन्धविवक्षा कृता तदा तु षष्ठी एव भवति इति उच्यते। आम्, कर्तृत्वेन सम्बन्धत्वेन विवक्षणीयम् इति तु वक्तुः इच्छा, एवं खलु। अग्रे कृद्योगलक्षणा षष्ठी तु न भवति। क्व? प्रकृते सताङ्गतम् इति कर्तृकर्मणोः कृति इति अग्रे पठिष्यते। कृद्योगलक्षणा षष्ठी तत्सूत्रमग्रे पठिष्यते। तत्तु न भवति। कुतः? न लोकेति निषेधः, नाम न लोकाव्ययनिष्ठा खलर्थतॄणाम् इति कृद्योगलक्षणषष्ठ्याः निषेधः अपि अस्ति, सः अग्रे वक्ष्यते। सः निषेधः अत्र प्रवर्तते। क्व? सदाङ्गतं कथं प्रवर्तते? तदर्थं किञ्चित् प्रतीक्षणीयं, यतोहि तत्सूत्रम् अस्माभिः अग्रे पठिष्यते। सम्यक्। ततः अग्रे उदाह्रियते। मूले पश्यन्तु, नाम सूत्रस्य एकम् उदाहरणं दत्तं। राज्ञः पुरुषः, सम्बन्धे षष्ठी अस्ति। तदनन्तरं सिद्धान्तः पठितः, भाष्योक्तः एव सिद्धान्तः। कर्मादीनामपि नाम भट्टोजिदीक्षितेन सरलीकृत्य उक्तः, कर्मादीनामपि सम्बन्धमात्रविवक्षायां षष्ठी एव। सताङ्गतं सद्भिः गतं नाम कर्तृत्वविवक्षायां तु सद्भिः गतमिति भवत्येव। सर्पिषो जानीते इति अग्रे उदाहरणं ददाति। कस्य? कर्मादीनामपि सम्बन्धमात्रविवक्षायाम्। इदानीमत्र करणत्व कथयति अग्रे, करणत्वविवक्षायां सर्विषा उपायेन प्रवर्तते इत्यर्थः। नाम अत्र करणत्वस्य अविवक्षा न, करणत्वस्य सम्बन्धमात्रविवक्षा क्रियते। सम्बन्धं पुरस्कृत्य करणत्वस्य विवक्षा अत्र क्रियते। सर्पिः यद्वर्तते तस्य ज्ञानक्रियया सम्बन्धविवक्षा उच्यते। अतः सर्पिषः इति षष्ठी विभक्तिः भवति। कथयति? करणत्वविवक्षायां सर्विषा उपायेन प्रवर्तते इत्यर्थः। करणत्वस्य सम्बन्धत्वविवक्षायां तु षष्ठी। कर्तराश्रिता सर्पिस्सम्बन्धिनी प्रवृत्तिरिति बोधः इति इत्यस्ति। कश्चन विशेषः वा न वा? सर्पिषः नाम घृतं निमित्तीकृत्य प्रवृत्तिमान् भवति इति भावः। घृतस्य
स्वीकारे वा अथवा इदं घृतं वर्तते इति अवबोध द्वारा घृतस्य सम्प्राप्त्यर्थं वा कथञ्चित् नाम तत्र सम्बन्धः प्राधान्येन विवक्ष्यते। अतः सर्पिषः जानीते इत्युच्यते। एवमपि अन्यदपि उदाहरणं ददाति। मातुः स्मरति इति कथयति। कर्मत्वविवक्षायां मातरं स्मरति इत्यर्थः। मानवः प्रकृते कर्मत्वविवक्षा वर्तते। तदा तु क्षन्तव्यः कर्मत्वविवक्षा यदा भवति मातरि कर्मत्वविवक्षा यदा भवति तदा तु द्वितीया मातरं स्मरति। अन्यथा कथयति कर्मत्वस्य शेषत्वविवक्षायां, शेषत्व नाम सम्बन्धत्वविवक्षायां तु देवदत्तकर्तृकं मातृसम्बन्धिस्मरणमित्यर्थः। कस्य? मातुः स्मरति इत्येतस्य नाम मातरं स्मरति इत्येव अर्थः, परन्तु सम्बन्धं पुरस्कृत्य तत्र बोधः भवति इति। देवदत्तकर्तृकं मातृसम्बन्धिस्मरणं नाम यत् स्मरणं वर्तते तत् मातृसम्बन्धी वर्तते इति भावः। एवं खलु? अतः अयं विषयः अत्र यत्नेन बुद्धौ स्थापनीयः। एवमेव अग्रे बहूनि उदाहरणानि यच्छन्नस्ति। नाम कर्मादीनामपि सम्बन्धमातृविवक्षायां षष्ठ्येव भवति इत्येतस्य वचनस्य। यतोहि एतादृशाः प्रयोगाः प्राचुर्येण दृश्यन्ते वाङ्मये, तदा कथं षष्ठी इति भ्रमः जायते। एतादृशाः नियमाः अथवा शब्दानुशासनं पठितं भवति चेत् अनायासेनैव तत्र स्पष्टता भवति। सम्यक्। ततः एधोदकस्योपस्कुरुते इत्यस्ति अग्रे। कोऽर्थः? एधः नाम काष्ठं, दकस्य अर्थात् जलस्य, उपस्कुरुते नाम एधः यद्वर्तते काष्ठं तद् दकस्य नाम उदकस्य नाम जलस्य उपस्कुरुते नाम तस्य गुणविशेषस्य ग्रहणं करोति इत्यर्थः। अस्तु, कथयति। एधशब्दः अकारान्तः पुल्लिङ्गः द्विधः वर्तते। एधशब्दः नपुंसकलिङ्गे अपि वर्तते, सकारान्तः, पुल्लिङ्गः अपि वर्तते। एधोदकस्य इत्यत्र द्विधा व्याख्यानम् अस्ति इति आदौ एव स्पष्टीकुर्वन्नस्मि। द्विधा व्याख्यानम् अत्र क्रियते। प्रथमया रीत्या व्याख्यानं क्रियमाणं वर्तते। नाम एधोदकस्योपस्कुरुते इत्यत्र इति वाक्ये एधशब्दः यः वर्तते सः शब्दः अकारान्तः वर्तते, पुल्लिङ्गश्च वर्तते। एवं खलु? कथयति। कारके इति सूत्रे एधाः पक्ष्यन्ते इति भाष्यप्रयोगात् नाम पुल्लिङ्गत्वं भाष्यं दृष्ट्वा अत्र ज्ञायते भोः इति। अग्रे कथयति। एधाश्च उदकानि च इति द्वन्द्वः। क्षन्तव्यः, इति द्वन्द्वात् षष्ठी। एधाश्च उदकानि च इति द्वन्द्वात् षष्ठी विभक्तिः भवति। ततः जातिरप्राणिनाम् एकवद्भावः अग्रे पठिष्यते। एदोधकम् इति एकपदभावः तेन क्रियते, अग्रे पठिष्यते। द्वन्द्वः चेत् एधोदके इति कुतः नोच्यते अथवा एधोदकानि इति कुतः नोच्यते, परन्तु अथवा एधोदके इति कुतः नोच्यते नाम एकवद्भावः अत्र जातिरप्राणिनाम् इत्यनेन सूत्रेण क्रियते। तच्च सूत्रम् अग्रे पठिष्यते। कथयति। कर्मत्वविवक्षायाम् एधोदकं शोषणगन्धद्रव्याधानादिना परिष्कुरुते इत्यर्थः। एधन् शोषयति खलु। किं कथयति पश्यन्तु। कर्मत्वविवक्षायाम् एधोदकं तत्र द्वितीया अस्ति, कर्मणि द्वितीया। शोषणगन्धद्रव्याधानादिना नाम तादृशगन्धद्रव्यं वर्तते येन शोषणं क्रियते, जलमयम् अथवा आर्द्रं स्यात्।
एधे, परन्तु अत्र तु द्वन्द्वः खलु आश्रितः, एधाश्च उदकानि च इति समाहारद्वन्द्वः नैव सत्यं, समाहारः वर्तते परन्तु एकोदभावः अपि अत्र उक्तः वर्तते। द्वन्द्वात् षष्ठी इत्युक्तं खलु, एकवद्भावः वर्तते जातिरप्राणिनां, तर्हि एधः इति पृथक्, एधाः पृथक्, उदकानि पृथक्, एवं खलु। कथयति एधोदकं शोषणगन्धद्रव्याधानादिना, नाम तत्र शोषणगन्धद्रव्यविशेषं स्थापयति, ततः परिष्कुरुते, नाम परिष्कारं करोति, किम् एधोदकम् इति भावः। तत्र एधानां वा उदकस्य वा पृथक् पृथक्तया परिष्कारं कुर्वन्नस्ति, अथवा एधोदकं सर्वं सम्मिलितं वर्तते, तयोः उभयोः परिष्कारं कुर्वन्नस्ति शोषणं कृत्वा इति अत्र उभयथापि अर्थः गृहीतुं शक्यः। अग्रे कथयति कर्मत्वस्य शेषत्वविवक्षायां तु एधोदकसम्बन्धि परिष्करणमिति बोधः। कस्य? एधोदकस्य इति षष्ठ्यन्तस्य सम्बन्धत्व विवक्षां पुरस्कृत्य एतादृशः अर्थः अवगतो भवति इति भावः। एधोदकसम्बन्धिपरिष्करणम् इति अर्थः अत्र अवगतः भवति इति। सम्यक्। ततः एधशब्दः साकारः इति न कथनीयम्, अत्र किञ्चित् लेखनदोषः जातः वर्तते। इति तु एकप्रकारेण बोधः पठितः अस्माभिः एतावत् पर्यन्तं, परिष्करणम् इति बोधः सम्यक्। इदानीम् अपरप्रकारेण अपि व्याख्यानमस्ति अस्य उदाहरणस्य। कस्य? एधोदकस्योपस्कुरुते। अपरप्रकारेण अधुना कथयन् अस्ति। किं कथयति? एधशब्दः नाम एधस् इति शब्दः सकारान्तः, साकारान्तः जातमस्ति, सकारान्तमिति कुर्वन्तु, सकारान्तः अपि अस्ति, नपुंसकलिङ्गः। कुतः? कोशप्रामाण्यं ददाति तत्र। काष्ठं दार्विन्धनं, काष्ठं दारु इन्धनं त्वेधः इद्ममेधः समित् स्त्रियाम् इति उक्तम्। इद्मम् एधः समित् स्त्रियाम् कथयति इति कोशात्। अपि च कथयति अग्रे यथैधांसि समिद्धोऽग्निः इत्यादि दर्शनाच्च तथा सति एधः दकस्य इति छेदः। कस्य? एधोदकस्य। तत्र सन्धिकारणवशात् हसिच इत्यादिकं कृत्वा एधोदकस्य नाम एधः दकस्य इति एवं रीत्या छेदः भवति इति भावः। कथयति उदकशब्दसमावेशे एध उदकस्य इत्यापत्तेः। उदकशब्दः यदि क्रियेत तर्हि तु एध उदकस्य इति स्यात्, एवं स्यात् तर्हि तु। परन्तु तथा न दृश्यते खलु। तर्हि सकारान्तः शब्दः यदि स्वीकर्तव्यः तर्हि एधोदकस्य नाम एधः दकस्य एवं तत्र छेदः अवगन्तव्यः इति भावः। कथयति उदकशब्दपर्यायः दकशब्दोऽप्यस्ति। नाम उदकशब्दः जलार्थे प्रयुज्यते खलु, तद्वत् तस्मिन्नेव अर्थे दकशब्दोऽपि अस्ति इति भावः। कथयति तत्र प्रामाण्यं ददाति। भुवनम् अमृतं जीवनं स्यात् दकञ्च इति हलायुधकोशात्। तथा च कथयति एधः कर्तृरूपम् एधः यद् वर्तते अर्थात् काष्ठम् उदकं कुरुते इत्यर्थः इति अपरः अर्थः। नाम एधः यद् वर्तते तद् उदकस्य परिष्करणं करोति। दकं नाम उदकं, तस्य परिष्करणं करोति इत्यर्थः खलु। कर्मत्वस्य शेषत्वविवक्षायां तु षष्ठी विभक्तिः भवति इति। कथयति प्रज्वलिताग्नितप्तोदकस्य गुणविशेषः वैद्यशास्त्रप्रसिद्धः। नाम विशिष्टैः काष्ठैः तत्र अग्निं प्रज्वाल्य उदकस्य परिष्कारं करोति इति वैदिकशास्त्रे वर्तते इति। अतः एवं प्रकारान्तरेण व्याख्यानम् उक्तं। नाम एधः दकस्य उपस्कुरुते। तर्हि वस्तुतः एधः दकं उपस्कुरुते इति तत्र कर्मणि द्वितीया खलु वक्तव्या, परन्तु तदेव शेषत्वविवक्षायां तत्र तदेव नाम कर्मत्वस्य शेषत्वविवक्षायां तु तत्र
शेषत्व नाम सम्बन्धत्वविवक्षायां तु षष्ठी विभक्तिः एव भवति इति भावः। यतोहि शेषः नाम सम्बन्धः इत्यर्थः। सम्यक्। ततः अग्रे कथयति भजे शम्भोश्चरणयोः इति इत्यस्ति। भजे क्रियापदं वर्तते, उत्तमपुरुषस्य एकवचनमिदं वर्तते। शम्भोः इति षष्ठ्यन्तमेव। चरणयोः एवं खलु। चरणयोः इत्यपि षष्ठी अस्ति, षष्ठीविभक्तेः द्विवचनान्तम्। तदेव कथयति व्याख्याता। अत्र चरणयोः कर्मत्वस्य शेषत्वविवक्षायां षष्ठी। यदा कर्मत्वेनैव विवक्षा तदा तु भजेः शम्भोश्चरणौ इत्यपि साधु। शम्भोः चरणौ भजे, अन्यथा भजेः अथवा शम्भोः चरणयोः भजे इत्यपि शक्यते। तर्हि शेषत्वविवक्षायां षष्ठी शम्भोचरणसम्बन्धि भजनम् इत्यर्थः। एवं खलु। फलानां तृप्तः इति अग्रे उच्यते। एतत् सर्वमपि तस्यैव कर्मादीनां सम्बन्धमात्रविवक्षायां षष्ठी इति सिद्धान्तस्यैव इमानि उदाहरणानि भवन्ति। सम्यक्। किमुक्तमग्रे? फलानां तृप्त इति कथयति। अत्रापि करणत्वस्य विवक्षा शेषत्वविवक्षायां षष्ठी फलसम्बन्धिनी तृप्तिरिति बोधः। एवं खलु। यदा तु करणत्वेनैव विवक्षा तदा तु फलैस्तृप्तः, फलैः तृप्तः, एवं खलु। तदा तदेव उदाहरणं भवति इति भावः। सम्यक्। इति षष्ठी शेषे इति प्रथमसूत्रे कश्चन विशेषो भवति। सम्यक्। एवं तर्हि देवदत्तः ग्रामं गच्छति। अत्र सम्बन्धविवक्षा चेत् देवदत्तः ग्रामस्य गच्छति एवमपि शक्यते, निश्चयेन शक्यते। उत्पीठिकायां तत्र मार्जनी अस्ति, उत्पीठिकायाः मार्जनी अस्ति। सम्बन्धत्वं पुरस्कृत्य तथापि शक्यते। यदि आदिशब्देन तत्र सर्वमपि कारकं गृहीतं भवति। विशेषेण कश्चन अपवादः यदि स्यात् सः अग्रे अस्माभिः अनुपदमेव सम्मुखीकरिष्यते। समीचीनम्। अस्तु। ततः अग्रे अधुना अग्रिमं सूत्रं पठामः। सूत्रं वर्तते षष्ठी हेतुप्रयोगे इत्यस्ति। षष्ठी इति प्रथमान्तं भवति। हेतोः प्रयोगः हेतुप्रयोगः तस्मिन् हेतुप्रयोगे। एवं प्रकृते हेतौ इत्यस्य अनुवर्तनं भवति। पश्यामः। हेतौ इत्यनुवर्तते कथयति व्याख्याता। अस्तु। तदा हेतौ द्योत्ये इति मूले अवलोक्यते। हेतुशब्दप्रयोगे हेतौ द्योत्ये एवं खलु। हेतुशब्दः तु आनुपूर्वरूपेणापि अपेक्षितः। हेतु इति ह एत उ हेतु इति। परन्तु हेतौ द्योत्ये हेतुः च नाम कः इति पूर्वं ज्ञातं। षष्ठी स्यात्। कथयति हेतुत्वद्योत्य नाम हेतुत्वे द्योत्य इत्यर्थः इति व्याख्यानं करोति व्याख्याता। अग्रे हेतुवाचकात् षष्ठी इति फलितं। हेतौ इति तृतीयां बाधित्वा षष्ठी भवति। उदाहरणं पश्यन्तु मूले। अन्नस्य हेतोर्वसति। एवं खलु। अन्नस्य हेतोर्वसति। अन्नं निमित्तीकृत्य वसति इति भावः। हेतुप्रयोगे किम् अन्येन वसति। हेतौ द्योत्ये किं नाम हेतुप्रयोगे किम् अन्येन वसति इत्यत्र हेतुशब्दस्य प्रयोगः नास्ति।
अतः षष्ठी अपि न भवति, तृतीयैव भवति। अन्नेन वसति, हेतु तृतीया। हेतौ द्योत्येति किम्? अन्नस्य हेतोस्तुभ्यं नमः। एवं खलु? अत्र हेतुत्वे द्योत्ये न हेतुत्वं द्योत्यं नास्ति। अन्नस्य हेतोस्तुभ्यं नमः। एवं खलु? तर्हि किमुक्तं तत्र? हेतौ द्योत्य नाम हेतुकारणत्वं तत्र गम्यमानं स्यात्, अथवा हेतुत्वं तत्र गम्यमानं स्यात्। अतः तत्र त्वं यः वर्तसे युष्मच्छब्दवाच्यः तुभ्यमिति, तत्र नाम तस्य सः तत्र हेतुत्वं न भजते। युष्मच्छब्दवाच्यः यः वर्तते तुभ्यं, तत्र चतुर्थी एव भवति। नमःशब्दयोगे चतुर्थी विभक्ति अपि कथेन अस्ति खलु अग्रे व्याख्याता, पश्यन्तु। अत्र युष्मच्छब्दान् न भवति, सत्यं। युष्मच्छब्दात् षष्ठी विभक्तिः न भवति इति। यतोहि हेतोः द्योत्यत्वम् अन्नस्य कारणात् वर्तते, न तु तव कारणात्। तव नाम युष्मच्छब्दवाच्यः यः वर्तते, अतः अत्र चतुर्थी एव भवति इति भावः। एवं खलु? इति कश्चन विशेषः। अग्रिमं सूत्रं पठामः। सर्वनाम्नस्तृतीया च इत्यस्ति। सर्वनाम्नः षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं। तृतीया प्रथमान्तं भवति। च इति अव्ययपदं भवति। एवं खलु? षष्ठीहेतुप्रयोगे अस्य अनुवर्तनम् अत्र भवति। हेतौ इत्यपि आयाति, व्याख्याता कथयति सर्वनाम्नः इति षष्ठी इत्यतः सर्वनाम्नः हेतुशब्दस्य चेति मूले पश्यन्तु। सर्वनाम्नः हेतुशब्दस्य च प्रयोगे हेतौ द्योते तृतीया स्यात् षष्ठी च, तृतीया अपि भवति, षष्ठी विभक्ति अपि भवति इति भावः। कथयति कस्मात् भवति इति अपेक्षायां सन्निहितत्वात् सर्वनाम हेतुभ्यां गम्यते इति अभिप्रेत्य उदाहरति केन हेतुना, मूले पश्यन्तु, केन हेतुना वसति। सर्वनाम्नः इति यदि पञ्चमी स्यात् तदा तु शब्दात् षष्ठी, तदा हेतुशब्दात् षष्ठी न स्यात् इति बोध्यम्। एवं खलु? नाम हेतु वाचकः सर्वनामशब्दः यः भवति, अपि च हेतुशब्दः च यः भवति, तस्मात् तादृशशब्दस्य प्रयोगे सति नाम सर्वनामशब्दः यः वर्तते, हेतु इति शब्दश्च यः वर्तते, ततः षष्ठीविभक्तिः अपि भवति, तृतीया विभक्तिः अपि भवति, षष्ठीविभक्तिः अपि भवति। अतः केन हेतुना वसति, कस्य हेतोः वसति इति उभयथा अपि शक्यते इति भावः। एकस्मिन्नेव वाक्ये यदि सर्वनामशब्दोऽपि वर्तते, हेतुशब्दोऽपि वर्तते यदि, तर्हि उभयत्रापि नाम सर्वनामशब्दात् हेतुशब्दात् तृतीया अपि भवति, चतुर्थी क्षन्तव्यः, षष्ठी अपि भवति इति भावः। सम्यक् इत्यस्ति कश्चन विशेषः। अग्रे वार्तिकम् एकम् अस्ति अत्र। निमित्तपर्यायप्रयोगे सर्वासां प्रायदर्शनम् इति। तत्र नाम सर्वासां नाम विभक्तीनां व्याख्याता कथयति निमित्तपर्यायाणां प्रयोगे, नाम निमित्तशब्दः अथवा निमित्तपर्यायाः ये शब्दाः वर्तन्ते तेषां प्रयोगे तेभ्यः नाम निमित्तपर्यायेभ्यः शब्देभ्यः तत्समानाधिकरणेभ्यश्च सर्वासां विभक्तीनां प्रायेण प्रयोगः भवति इत्यर्थः इति। यथा किन्निमित्तं वसति, तत्र निमित्तशब्दः तु अस्ति एव, तत्समानाधिकरण्यं भजते किम् इति शब्दः, अतः उभयत्रापि समानैव विभक्तिः। सर्वासां नाम सर्वासां विभक्तीनाम् इति भावः, दर्शनं भवति। यदा किन्निमित्तं वसति, केन निमित्तं वसति, कस्मै निमित्ताय वसति, एवं किं कारणं, को हेतुः, किं प्रयोजनम् इत्यादि व्याख्याता कथयति।
किन्निमित्तं वसति इति प्रथमान्तं द्वितीयान्तं च ज्ञेयम्। किन्निमित्तं वसति प्रथमान्तमपि भवति द्वितीया, यतोहि निमित्तमिति शब्दः नपुंसकलिङ्गे इत्यादि। तर्हि केन निमित्तं, कस्मै निमित्तम् इत्यादि इत्यादि कथयति। कस्मान् निमित्तं, कस्य निमित्तं, कस्मिन् निमित्ते। पर्यायग्रहणस्य प्रयोजनमाह। एवं किं कारणमिति इत्यादि मूले पश्यन्तु। किं यतोहि कारणशब्दः अपि निमित्तपर्यायः खलु। अतः किं कारणं प्रथमा, किं कारणं द्वितीया, केन कारणेन तृतीया, केन कस्मै कारणाय चतुर्थी, कस्मात् कारणात् पञ्चमी, कस्य कारणस्य षष्ठी, कस्मिन् कारणे सप्तमी, एवं खलु। को हेतुः, हेतुशब्दः अपि तदेव निमित्तवाचकः। अतः कः हेतुः, कं हेतुः, कं हेतुं, केन हेतुना, कस्मै हेतवे, कस्मात् हेतोः, कस्य हेतोः, कस्मिन् हेतौ। प्रयोजनं, प्रयोजनशब्दम् अपि तत्पर्यायः एव, निमित्तपर्यायः। अतः किं प्रयोजनं, किं प्रयोजनं, केन प्रयोजनेन, कस्मै प्रयोजनाय, कस्मात् प्रयोजनात्, कस्य प्रयोजनस्य, कस्मिन् प्रयोजने, एवं खलु इति भावः। कथयति प्रायग्रहणस्य प्रयोजनमाह प्रायग्रहणादिति। मूले पश्यन्तु, प्रायग्रहणात् असर्वनाम्नः प्रथमा द्वितीये स्तः इति। प्रथमा द्वितीये स्तः असर्वनाम्नः, सर्वनामशब्दः यः नास्ति। तत्र उदाहृतं खलु किं, ज्ञानेन निमित्तेन हरिः सेव्यः। अत्र ज्ञानं निमित्तं हरिः सेव्यः इति वक्तुं न शक्यते, द्वितीया वा वक्तुं न शक्यते। चतुर्थी, ज्ञानाय निमित्ताय हरिः सेव्यः। पञ्चमी, ज्ञानात् निमित्तात् हरिः सेव्यः। षष्ठी, ज्ञानस्य निमित्तस्य हरिः सेव्यः। सप्तमी, ज्ञाने निमित्ते हरिः सेव्यः इति भवितुम् अर्हति इति। तदेव ज्ञानाय निमित्ताय इत्यादि इति मूले उक्तमेव। सम्यक् व्याख्याता कथयति, एवञ्च षष्ठी हेतुप्रयोगे सर्वनामस्तृतीया च इति सूत्रद्वयं न कर्तव्यमिति भावः। एवं खलु, इदं वार्तिकमस्ति चेत् तस्य सूत्रस्य अपेक्षैव नास्ति इति कथयति अस्माकं ग्रन्थकारः। सम्यक्, अग्रे गच्छामः, अग्रिमं सूत्रं पश्यामः। आम्, तत्र अन्यारादितरर्थे दिक्शब्दानां सूत्रोदादाहि युक्तेति सूत्रपठनवेलायाम् अस्माभिः षष्ठ्यत्तसर्थप्रत्ययेन इत्यस्य अपवादः भवति दिक्शब्दांशे। अन्यारादितरर्थे दिक् इति सूत्रमिति पठितमासीत् इति भवन्तः स्मरेयुः। तत्र दिक्शब्दांशे षष्ठ्यतसर्थप्रत्ययेन इति अपवादः भवति। अन्यारादितरर्थे दिक् इत्येतस्य दिग्विषये। अतः सः विशेषः अधुना अत्र पठिष्यते, अत्र ज्ञास्यते। पूर्णतया इदं सूत्रम् अस्माभिः अधुना पठनीयं वर्तते। सम्यक्, सूत्रं वर्तते एवं, षष्ठ्यतसर्थप्रत्ययेन इत्यस्ति। तत्र सूत्रे प्रथमं पदं वर्तते षष्ठी इति। इदं प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। द्वितीयं पदं भवति अतसर्थप्रत्ययेन, तृतीयान्तं भवति खलु। कथं विग्रहः, अतसः अर्थः अतसर्थः, षष्ठी तत्पुरुषो भवति। अतसर्थस्य इव अर्थः यस्य सः अतसर्थर्थः, सः क्षन्तव्यः, अतसः अर्थः अतसर्थः, ततश्च अतसर्थः च असौ प्रत्ययश्च अतसर्थप्रत्ययः इति एवं विग्रहः। कर्मधारये समासः भवति।
अस्तु, अस्य सूत्रस्य परिच्छेदमात्रम् अद्य कृतम्। अत्र किं किम् अनुवर्तते, कश्च सूत्रार्थः इत्यादिकं सर्वमपि वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे त्रिंशः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।